श्रीमद् वाल्मीकिरामायणम् अयोध्याकाण्डम् एकोनषष्टितमः सर्गः। पृष्टः सुमन्त्रः पुनरपि रामस्य वने प्रयाणम् अयोध्यां प्रति निवृत्तिसमयदृष्टां स्थिरचराद्यवस्थाम् अयोध्याद्यवस्थास्त अद्यवस्था च वर्णयति। शोकाविष्टो दशरथः सुमन्त्राग्रे बहुशः प्रलपति। मम त्वश्वा निवृत्तस्य न प्रावर्तन्त वर्त्मनि उष्णामश्रु विमुच्छन्तो रामे प्रस्थिते वनम् उभाभ्यां राजपुत्राभ्यामत कृत्वाहमञ्जलिम्। प्रस्थितो रथमास्थाय तदुःखमपि धारयन् गुहेन सार्धं तत्रैव स्थितोऽस्मि दिवसां बहून्। आशया यदि मां रामः पुनःशब्दापयोदिति विषये ते महाराज महाव्यसनकीर्षिताः। अपि वृक्षाः परिब्लाना समुष्पाङ्गुरकोरकाः सपुष्पाङ्कुरकोरकाः अपि वृक्षाः परिब्लानाः प्रारिब्लाना सपुष्पाङ्कुरकोरकाः। उपतप्तोदका नद्य प्लवलानि सरांसि च परिशुष्कपलाशानि वनान्युपवनानि च न च सर्पन्ति सत्त्वानि व्याला न प्रसरन्ति च। रामशोकाभिभूतं तं निष्कूजमिव तद्वनं लीनपुष्कपत्राश्च नद्यश्च खलु शोधकाः। सप्त पद्मा पद्मिन्यो लीनमीनविहङ्गमाः। जलजानि च पुष्पाणि माल्यानि स्थलजानि च नातिभान्त्यल्पगन्धीनि अल्पगन्धीनि फलानि च यथा पुरम्। अत्रोद्यानानि शून्यानि प्रलीनविहगानि च न चाभिरामाना रामान् पश्यामि मनुजशभ। प्रविशन्तमयोध्यायां न कश्चित् अभिनन्दति नरा राममपश्यन्तो निःश्वसन्ति मुहुर्मुहुः। देवराजरथं दृष्ट्वा विना राममिहागतं दूरादश्रुमुखः सर्वो राजमार्गे गतो जनः। इत्यैर्विमानैः प्रासादैरवेक्ष्य रथमागतम् हाहाकार कृता नार्यो रामादर्शनकर्षिताः। आयतैर्विमलैर्नेत्रैरश्रुवेगपरिप्लुतैः अन्योन्य अभिवीक्षन्ते अव्यक्तमार्ततरा स्त्रियः। मित्राणामुदासीनजनस्य च अहमार्ततया कञ्चित् विशेषं नोपलक्षये। अप्रहृष्टमनुष्या च दीननागतुरङ्गमा आर्तस्वरपरिब्लानं विनिश्वसितं निःस्वनाः। निरानन्दा महाराज तामप्रवा प्रव्राजनातुरा कौसल्या पुत्रहीनेव अयोध्या प्रतिभाति मे। सूतस्य वचनं श्रुत्वा वाचा परमदीनया बाष्पोपहतया सूतम् इदं वचनमब्रवीत् कैकेया विनियुक्तेन पापाभिजनभावया। मया न मन्त्रकुशलैर्वृद्धैः सह समर्थितम् न सुहृद्
सुहृद्भिर्न च मात्यैर्मन्त्रयित्वा सनैगमैः मया यमर्थः सम्मोहात् स्त्रीहेतो सहसा कृतः भवितव्यतया नूनम् इदं वा व्यसनं महत् कुलस्यास्य विनाशाय प्राप्तं सूतयदृच्छया सूतयद्यस्ति ते किञ्चिन् मयापि सुकृतं कृतं त्वं प्रापयाशु मां रामं प्राणासन् त्वरयन्ति मां यद्यद्यापि ममैवाज्ञा निवर्तयतु राघवं न शक्ष्यामि विना रामं मुहूर्तमपि जीवितुम् अथवापि महाबाहुर्गतो दूरं भविष्यति मामेव रथमारोप्य शीघ्रं रामाय दर्शय वृत्तध्रंष्ट्रो महेश्वासः क्वासौ लक्ष्मणपूर्वजः यदि जीवामि साध्वेनं पश्येयं सीतया सह लोहिताक्षं महाबाहुं मामुक्तमणिकुण्डलं रामं यदि न पश्येयं गमिष्यामि यमक्षयम् अतो नु किं दुःखतरं योऽहमिक्ष्वाकुनन्दनम् इमावस्था आपन्नो नेह पश्यामि राघवं हा राम रामानुजहा हा वैदेहि तपस्विनि न मां जानीत दुःखेन म्रियमाणमनाथवत् सतेन राजा दुःखेन भृशमर्मश्रित चेतनः अवगाढ सुदुष्पारं शोकसागरमब्रवीत् रामशोकमहावेगः सीताविरह पारगः श्वसितेर्मिमहावर्तो बाष्पवेगजवलाधिव जलाविलः बाहुविक्षेपमीनोऽसौ विक्रन्ति तमहात्मनः प्रकीर्णकेशशैवालः कैकेयी वडवामुखः ममाश्रुवेगप्रभवः कुब्जावाक्य महाग्रहः वरवेलो नृशंसाया रामप्रव्राजनायतः यस्मिन् भत निमग्नोऽहं कौसल्ये राघवं विना दुस्तरो जीवता देवी मयायं शोकसागरः उभोभनं योऽहमिहाद्य राघवं तितृक्षमाणेन लभे स लक्ष्मणम् इतीव राजा विलपन् महायशा पपाततूर्णं शयने स मूर्च्छितः इति विलपति पार्थिवे प्रणष्टे करुणातरं द्विगुणं च रामहेतोः वचनं अनुनिशम्य तस्य देवी भयमगमत् पुनरेव राममाता इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे एकोनषष्टितमः सर्गः।